अथ पञ्चमः सर्गः। ऋष्यमूकात्तु हनुमान् गत्वा तं मलयं गिरिम् आचचक्षे तदाबीरौ कपिराजाय राघवौ। अयं रामो महाप्राज्ञ सम्प्राप्तो दृढविक्रमः लक्ष्मणेन सह भ्रात्रा रामोऽयं सत्यविक्रमः। इक्ष्वाकूणां कुले जातो रामो दशरथात्मजः धर्मे निगदितश्चैव पितुर्निर्देशकारकः। राजसूयाश्वमेधैश्च बह्निर्येनाभितर्पितः दक्षिणाश्च तथोत्सृष्टा गावः शतसहस्रशः। तपसा सत्यवाक्येन वसुधायेन पालिता स्त्रीहेतोस्तस्य पुत्रोऽयं रामोऽरण्यं समागतः। तस्यास्य वसतोऽरण्ये नियतस्य महात्मना रावणेन हृता भार्या सत्त्वां शरणमागतः। भवता सत्यकामौ तौ भ्रातरौ रामलक्ष्मणौ प्रगृह्य चार्चयस्वेतौ पूजनीयतमा बुभौ। भवता सत्यकामौ तौ भ्रातरौ रामलक्ष्मणौ प्रगृह्य चार्चयस्वैतौ पूजनीयतमा बुभौ। श्रुत्वा हनुमतो वाक्यं सुग्रीवो वानराधिपः दर्शनीयतमो भूत्वा प्रीत्योवाच च राघवम्। भवान् धर्मावनीतश्च सुतपाः सर्ववत्सलः आख्याता वायुपुत्रेण तत्त्वतो मे भवद्गुणाः। तन्ममैवैष सत्कारो लाभश्चैवोत्तमः प्रभो यत्त्वमिच्छसि सौहार्दं वानरेण मया सह। रोचते यदि मे सख्यं बाहुरेश प्रसारितः गृह्यतां पाणिना पाणिर् मर्यादा बध्यतां ध्रुवा। एतत्तु वचनं श्रुत्वा सुग्रीवस्य सुभाषितं सम्प्रहृष्टमनाहस्तं पीडयामास पाणिना। हृष्टः सौहृदमालम्ब्य पर्यश्वजत पीडितम् ततो हनुमान् संत्यज्य भिक्षुरूपमरिन्दमः। काष्ठयोः स्वेन रूपेण जनयामास पावकम् दीप्यमानं ततो वह्निम् पुष्पैरभ्यर्च्य सत्कृतम्। तयोर्मध्ये तु सुप्रीतो निदधौ सुसमाहितः ततोऽग्निम् दीप्यमानन्तौ चक्रतुश्च प्रदक्षिणम्। सुग्रीवो राघवश्चैव वयस्यत्वमुपागतौ ततः सुप्रीतमनसौ ताबुभौ हरिराघवौ। अन्योन्यमभिवीक्षन्तौ न तृप्तिमभिजग्मतुः त्वं वयस्योऽसि हृद्यो मे एकं दुःखं सुखं च नौ। सुग्रीवो राघवं वाक्यमित्युवाच प्रहृष्टवत् ततः सुपर्णबहुलां भङ्क्त्वा शाखां सुपुष्पिताम्। सालस्यास्तीर्य सुग्रीवो निशशादस राघवः लक्ष्मणायत संहृष्टो हनुमान्मारुतात्मजः। शाखां चन्दनवृक्षस्य ददौ परमपुष्पिताम्
ततः प्रहृष्टः सुग्रीवः स्लक्ष्णम् मधुरया गिरा प्रत्युवाच तदा रामम् हर्षव्याकुललोचनः अहम् विनिकृतो राम चरामीह भयार्दितः हृतभार्यो वने त्रस्तो दुर्गमेतदुपाश्रितः सोऽहम् त्रस्तो वने भीतो वसाम्युद्भ्रान्तचेतनः बालिनानि कृतो भ्रात्रा कृतवैरश्च राघव बालिनो मे महाभाग भयार्तस्याभयम् कुरु कर्तुमर्हसि काकुस्थ भयम् मे न भवेद्यथ एवमुक्तस्तु तेजस्वे धर्मज्ञो धर्मवत्सलः प्रत्यभाषत काकुस्थः सुग्रीवम् प्रहसन्निव उपकारफलम् मित्रम् विदितम् मे महाकपे बालिनम् तम् वदिष्यामि तव भार्यापहारिणम् अमोघा सूर्यसङ्काशा ममे मे निशिताः शराः तस्मिन् बालिनि दुर्वृत्ते निपतिष्यन्ति वेगिताः कङ्कपत्रप्रतिच्छन्ना महेन्द्राशनिसन्निभाः तीक्ष्णाग्रारिजुपर्वाणः सरोषा भुजगा इव तमद्य बालिनम् पश्य तीक्ष्णैराशीविशोपमैः शरैर्विनिहतम् भूमौ प्रकीर्णमिव पर्वतम् स तु तद्वचनम् श्रुत्वा राघवस्यात्मनोहितम् सुग्रीवः परमप्रीतः परमम् वाक्यमब्रवीत् तव प्रसादेन नृसिंहवीरो प्रियाम् च राज्यम् च समाप्नुयामहम् तथा कुरु त्वम् नरदेव वैरिणम् यथा न हिंस्यात् स पुनर्ममाग्रजम् तव प्रसादेन नृसिंहवीर प्रियाम् च राज्यम् च समाप्नुयामहम् तथा कुरु त्वम् नरदेव वैरिणम् यथा न हिंस्यात् स पुनर्ममाग्रजम् सीताकपीन्द्रक्षणदाचराणाम् राजीवहेमज्ज्वलनोपमानि सुग्रीवरामप्रणयप्रसङ्गे वामानि नेत्राणि समम् स्फुरन्ति इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे पञ्चमः सर्गः